ओम मणित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। तत्रापि नाम नपुंसकलिङ्गाधिकारः इत्याख्यस्य अवान्तरप्रकरणस्य द्वितीयः पाठः गतपाठः सम्पन्नः। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं यत् पठितं तद् द्वन्द्वैकत्वम् इति। द्वन्द्वसमासे एकत्वं नाम समाहारद्वन्द्वे नपुंसकता भवति। पाणिपादं पाणी च पादौ च पाणिपादम् इति पठितं। ततः अभाषायां हेमन्तशिशिरावहोरात्रे च इति। नाम अभाषा नाम वेदविषये तत्र हेमन्तशिशिरौ अपि च अहोरात्रे इति अनयोः शब्दयोः पूर्वलिङ्गस्य निपातनं भवति समस्तपदयोः। ततः अनङ्कर्मधारयस्तत्पुरुषः इति अधिकारः पठितः। ततः अनल्पेच्छाया इति सूत्रं पठितं। शरच्छायमिति तस्य उदाहरणं दृष्टं। राजामनुष्यपूर्वासभः इति अग्रिमं सूत्रं पठितम्। इनसभम् इति तस्य उदाहरणं पठितं। सुरासेनाच्छायाशालानिशाः स्त्रियान् च इति सूत्रं पठितम्। अपवादभूतम् एते शब्दाः तु तत्र नाम स्त्रीलिङ्गे भवन्ति यदा उत्तरपदत्वेन एते शब्दाः भवन्ति तदा। ततः यवसुरा यवसुरं, ब्राह्मणसेना ब्राह्मणसेनं, वृक्षच्छाया वृक्षच्छायं, गोशाला गोशालम् इत्यादीनि उदाहरणानि पठितानि। ततः परवत्, अत्र पाठभेदेन शिष्टं परवत् इत्यपि दृष्टम्। अन्यस्तत्पुरुषः परवल्लिङ्गः स्यात् रात्राह्नाः पुंसि च पुंसि। अन्यः तत्पुरुषः नाम तत्र अहोरात्रः इति पठितं। पूर्वरात्रः इति च नैव अर्धपिप्पली इति पठितं। रात्राह्नाः पुंसि च इत्यस्य अहोरात्रः इत्यादीनि उदाहरणानि स्मृतानि, यानि पूर्वं पठितान्यासन्। ततः अपथपुण्याहे नपुंसके इति। तत्र अपथ इति शब्दः पुण्याः इति शब्दः च नपुंसकलिङ्गे भवति इति तत्र उक्तं। तदनन्तरं सङ्ख्यापूर्वा रात्रिः नाम नपुंसकलिङ्गे भवति इति अर्थः पठितः। त्रिरात्रम् इति पठितं। तत्र प्रत्युदाहरणं पठितं सर्वरात्रः इति। तदनन्तरं द्विगुः स्त्रियान् च इति सूत्रं पठितं। व्यवस्थया पञ्चमौली त्रिभुवनम् अर्थात् तदेव अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति। अपि च पात्राद्यन्तत्वान्न इति च यदुच्यते तत्प्रकृते भवति। ततः इसुसन्तः इति सूत्रं पठितं। इसन्तः हविः इति उदाहरणम्, इसन्तं हविः इति उदाहरणम्, उसन्तं तत्र धनुः इति च उदाहरणं पठितं। ततः अर्चिः स्त्रियान् च इति अग्रिमं सूत्रं पठितम्। इसन्तत्वेपि अर्चिः स्त्रियान् नपुंसके च स्यात्, इयम् इदं वा अर्चिः इति उदाहरणं पठितं। ततः छदिः स्त्रियामेव इति अग्रिमं सूत्रं पठितम्। इयं छदिः इति। तत्र उक्तं छाद्यते अनेन इति छदेश्चुरादिण्यन्तात् अर्चिषुचि इत्यादिना इस्मन् इत्यादिना ह्रस्वः पटलं छदिः इत्यमरः। तत्र पटलसाहचर्यात् छदिशः क्लीबतां वदन्तः अमरव्याख्यातारः उपेक्ष्याः इति उक्तम्। ततः मुखनयनलोहवनमांसरुधिरकार्मुकविवरजलहलधनान्नाभिधानानि इति अग्रिमं सूत्रं पठितम्। एतेषाम् अभिधायकानि क्लीबे स्युः मुखमाननं, नयनं लोचनं, लोहं कालं, वनं गहनं, मांसमामिषं, रुधिरं रक्तं, कार्मुकं शरासनं, विवरं बिलं, जलं वारि, हलं लाङ्गलं, धनं द्रविणम्, अन्नमशनम् इति तत्र उदाहरणानि पठितानि। ततः उक्तम् अस्यापवादानाः त्रिसूत्र्या
ततः सीरार्थौदनाः पुंसि सीर अर्थ ओदन एते शब्दाः पुल्लिङ्गे भवन्ति इति पठितं। ततः वक्त्रनेत्राण्यगाण्डीवानि पुंसि च इति अग्रिमं सूत्रं पठितं। वक्त्रो वक्त्रं नेत्रो नेत्रम् अरण्योरण्यं गाण्डीवो गाण्डीवम् इमानि उदाहरणानि तत्र दृष्टानि। ततः अटवीस्त्रियाम् अटवीशब्दस्तु स्त्रीलिङ्गे भवति इति पठितं। लोपदः इति अग्रिमं सूत्रं पठितं। तत्र लोपदः शब्दः नपुंसकलिङ्गे भवति। कूलं स्थलम् इति इमानि अत्र उदाहरणानि दृष्टानि। ततः तूलोपलतालकुसूल तरलकम्बलदेवलवृषलाः पुंसि इति अग्रिमं सूत्रं पठितम्। अयं तूलः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः शीलमूलमङ्गलसालकमलतलमुसल कुण्डलपललमृणालवालनिगलपलालविडाल खिलशूलाः पुंसि च एते नपुंसकलिङ्गे अपि भवन्ति शब्दाः, पुल्लिङ्गे अपि भवन्ति। इदं शीलम् अयं शीलः इत्येवं रीत्या रूपाणि भवन्ति। रूपाणि अत्र अस्माभिः दृष्टानि। एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। अयम् अस्माकं क्रमे लिङ्गानुशासनस्य अष्टमः पाठः प्रवृत्तः अभूत्। तत्रापि नपुंसकलिङ्गाधिकारः इति अवान्तरप्रकरणस्य द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् लिङ्गानुशासनमित्याख्यस्य प्रकरणस्य अस्माकं क्रमे नवमः पाठः तत्र आरब्धः भवति। अपि च नपुंसकलिङ्गाधिकारः इति अवान्तरप्रकरणस्य च तृतीयः पाठः अयम् आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति सङ्ख्येति। मूलं पश्यामश्चेत् सूत्रं भवति शतादिस्सङ्ख्या इति। तत्र शतादिः इति नाम प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सङ्ख्या इति प्रथमाविभक्तेः एकवचनान्तमेव भवति। अत्र शत आदिः यस्याः सा शतादिः एवमुच्यते। एवं खलु अर्थः स्पष्टः एव अस्ति। नपुंसके इति अधिकारः, लिङ्गमिति च अधिकारः अनुवर्तते। नाम तत्र या सङ्ख्या शतादिः वर्तते सा सङ्ख्या नपुंसकलिङ्गे भवति इति। अपि च शतशब्दस्यापि अत्र अन्तर्भावः भवति। तत्र शतं सहस्रं शता इति। शतादिरिति किम् एक द्वौ बहवः, सङ्ख्येति किं शतशृङ्गो नाम पर्वतः इति प्रत्युदाहरणानि च प्रकृते प्रदत्तानि वर्तन्ते। व्याख्याता किं कथयति सङ्ख्यावाचित्यर्थ इति तावदेव उक्तवान् अस्ति। ततः अग्रिमसूत्रं प्रति सः गच्छन्नस्ति। अस्तु, वयं पश्यामः। तदेव शतादिः सङ्ख्या नास्ति एषा का, एक इति वा द्वि इति वा अथवा बहु इति वा। अतः तत्र नपुंसकता न भवति, परन्तु विशेष्यनिघ्नता भवति। अतः एको द्वौ बहवः इति वा, एकं द्वे बहु इति वा, एका द्वे बहु इति वा, एवं रीत्या आसां विशेष्यनिघ्नता भवति सङ्ख्यानां। सङ्ख्येति किं शतशृङ्गो नाम पर्वतः इत्युच्यते। तत्र अयं शब्दः संज्ञात्वेन प्रयुक्तः वर्तते। शतशृङ्गाणि यस्य इति वा विग्रहे सति संज्ञा काचित् एषा वर्तते इति कृत्वा प्रकृते सम्पन्नस्य पदस्य सङ्ख्यात्वं नास्ति अन्यपदार्थप्रधानत्वात्। अत्र तु पर्वतत्वं पर्वतार्थः भवति इति कृत्वा प्रकृते तत्र नाम नपुंसकता न भवति। अपि तु पर्वतः यः अस्ति विशेष्यभूतः तस्य लिङ्गम् आश्रयति शतशृङ्ग इति शब्दः। शतम् इति दशतः परिमाणम् अस्य दशतः परिमाणमस्य इति विग्रहे पङ्क्तिविंशति इति सूत्रद्वारा तत्र शब्दः शतशब्दः तत्र निपात्यते, एवं खलु इति। तत्र सहस्र इति सहः अर्थात् बलम् अस्मिन् अस्ति इति विग्रहे तत्र सहस शब्दः यः भवति तस्मात् रप्रत्यये सति औणादिके
रप्रत्यये सति सहस्र इति शब्दः च सिद्धः भवति। प्रकृतिप्रत्ययविभागः अत्रापि नूनं शक्यः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। शतायुत् मूले सूत्रं पश्यामश्चेत् सूत्रं भवति शतायुतप्रयुताः पुंसि च इति। तत्र शतश्च अयुतश्च प्रयुतश्च शतायुतप्रयुताः इति इतरेतरयोगद्वन्द्वः प्रकृते भवति। पुंसि इति सप्तम्यन्तं च इति अव्ययपदम्। तत्र नाम एते त्रयः शब्दाः नपुंसकलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति। अतः एव मूले उक्तम् ऐन् शतः इदं शतमित्यादि। एवमेव तत्र अयम् अयुतः इदम् अयुतं दशसहस्रात्मकसङ्ख्यायाः नाम इदं भवति। ततः अयं प्रयुतः अयं प्रयुतं दशलक्षपरिमिता संख्या प्रयुतशब्देन उच्यते। व्याख्याता अत्र किं कथयति? अयं शतशब्दः अनन्तवाची शतादिः इति पूर्वसूत्रापवादोऽयम् इति उच्यते। अस्तु, एतावानेव विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना वयं पठामः। लक्षाकोटी इति व्याख्याता तत्र इङ्गितं करोति। मूलं यदि पश्यामः तर्हि लक्षाकोटिस्त्रियाम् इति भवति तत्र सूत्रं। तत्र लक्षा इति प्रथमाविभक्तेः एकवचनान्तं भवति। कोटिः इति प्रथमाविभक्तेः एकवचनान्तमेव भवति। स्त्रियाम् इति सप्तम्यन्तं भवति। सङ्ख्या इत्यनुवर्तते, लिङ्गम् इति चानुवर्तते। नाम तत्र संख्यावाची लक्षाशब्दः कोटिशब्दश्च स्त्रीलिङ्गे भवति इत्युच्यते। इयं लक्षा इयं कोटिः वा लक्षा नियुतं च तत् इति अमरात् क्लीबेऽपि लक्षम् इति उच्यते। एवं खलु, क्लीबेऽपि भवति, तत् प्रयोगानुसारमेव अवगन्तव्यं। लिङ्गं लोकात् लक्षम् इति व्यवहारः पर्याप्तः श्रूयते, अतः क्लीबेऽपि भवति इत्युच्यते। एवं खलु इति एतावान् विशेषः अत्र भवति। प्रकृते लक्षदर्शने इति धातोः गुरोश्च हल इति सूत्रेण अप्रत्ययः भवति। अदन्तलक्षणे टापि सति लक्षा इति शब्दः सिद्धः भवति। नपुंसकलिङ्गे तु तत्र प्रकारान्तरेण रूपसिद्धिः वक्तव्या, पचाद्य च वा अथवा प्रकारान्तरेण द्रष्टव्यम्। कोटि इत्यत्र कुटकौटिल्ये इति धातोः औणादिकः इप्रत्ययः भवति। औणादिसूत्रं भवति अच इः, तेन इप्रत्ययः भवति इति च अत्र अवगन्तव्यम्। तत्र उक्तं मूले एतयोः अपि सङ्ख्यावाचकत्वान् नपुंसकत्वे प्राप्ते इदम् इति। एवं खलु, क्लीबेऽपि इति। एवं च अयम् अर्धर्चादिषु द्रष्टव्यः शब्दः इति व्याख्यातुः अभिप्रायः। अर्धर्चादयः पुंसि च पुंसि, एवं पूर्वपाणिनिसूत्रद्वारा अस्माभिः पठितम् अस्ति खलु, अतः इति अयमस्ति विशेषः अत्र। अग्रिमं सूत्रं भवति शङ्कुः पुंसि इत्यस्ति। शङ्कुः इति प्रथमाविभक्तेः एकवचनान्तं भवति। पुंसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। सङ्ख्या इत्यनुवर्तते, लिङ्गम् इति च अनुवर्तते। शङ्कु इति शब्दः सङ्ख्यावाचकः भवति। सः पुल्लिङ्गे भवति। शकी शङ्कायाम् इति धातोः खरुशङ्कु पीयु इत्यादि औणादिसूत्रद्वारा अयं शब्दः कुप्रत्ययान्तः निपात्यते। शङ्कुः पुंसि इत्यनेन पुल्लिङ्गता तत्र भवति। अयं सहस्रः इदं सहस्रम्, ततः पूर्वं किं सहस्रः क्वचित् अयं सहस्रः इदं सहस्रं, नाम क्वचित् एवं पाठः अपि दृश्यते, सहस्रः पुंसि। व्याख्याता किं कथयति पश्यामः। अस्य शङ्कुशब्दस्य संख्याविशेषवाचकत्वात् शतादिः संख्या इति नपुंसकत्वे प्राप्ते अयमारम्भः। सहस्रः क्वचिदिति अर्थविशेषः इत्यर्थः। सहस्रशीर्षः पुरुषः, सहस्राक्षः, सहस्रपात् इत्यत्र अनन्तरवाची इति। क्वचित् किमुक्तवान्? क्वचिदिति अर्थविशेषः इत्यर्थः। सहस्रशीर्षः पुरुषः इति उच्यते। उदाहरणं यच्छन्नस्ति। सहस्राक्षः सहस्रपात् यजुर्वेदमन्त्रः वर्तते खलु।
इत्यत्र अनन्तरवाची इति। नाम क्वचित् इत्यनेन अर्थविशेषः इत्यर्थः इत्युच्यते। नाम शङ्कुशब्दः एवं अर्थे प्रयुज्यते वा इति। न चात्र सहस्रशब्दस्य अनन्तपरत्वे नाम वेदे सङ्ख्यापरत्वाभावेन सहस्रपादित्यत्र सङ्ख्यासु पूर्वस्य इति पादशब्दान्त्यलोपो न स्यादिति वाच्यं। नियतविषयपरिच्छेदकत्वरूपसङ्ख्यात्वाभावे अपि यथा कथञ्चित् सङ्ख्यायाः प्रतीतेरिति लोपः। वस्तुतश्छान्दसो लोपः इति तु उचितम् इति लोपप्रकारः व्याख्यात्रा उक्तः वर्तते। बहु नाम परन्तु क्षन्तव्यः, तत्र तु मूले तु पृथक्तया सूत्रपरिगणनमेव अस्ति खलु। शङ्कुः पुंसि इति उक्त्वा सहस्रः क्वचित् इति सूत्रत्वेनैव परिगणितं वर्तते। अतः अत्र किञ्चित् अवधानं कर्तव्यं। मया एव तत्र दर्शने प्रयोगः। सहस्रः क्वचित् इत्यतः पूर्वं सङ्ख्या न दृष्टा। अतः सहस्रः इति तत्र पुल्लिङ्गे प्रथमविभक्तेः एकवचनान्तं भवति, क्वचित् इति तु अव्ययं भवति। सम्यक् इति अस्ति विशेषः। अग्रिमं सूत्रमधुना पश्यामः। सूत्रं भवति मन्द्यच्को कर्तरि इति अस्ति। मन् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। द्व्यच्कः इति अपि प्रथमाविभक्तेः एकवचनान्तं भवति। अकर्तरि इति सप्तमीविभक्तेः एकवचनान्तं भवति। द्वौ अचौ यस्मिन् सः द्व्यच्कः, न कर्ता अकर्ता तस्मिन् अकर्तरि इत्येवं च विग्रहः भवति। सम्यक्। नपुंसकम् इति लिङ्गम् इति एतदधिकारद्वयमत्र अनुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। तत्र मन् प्रत्ययान्तः द्व्यच्कः क्लीबः स्यात् न तु कर्तरि इति। मन् प्रत्ययः अन्ते स्यात्, स च शब्दः यस्य शब्दस्य अन्ते मन् प्रत्ययः भवति सः नपुंसकलिङ्गे स्यात्, न तु कर्तरि, परन्तु कर्तृर्थे सः मन् प्रत्ययः न स्यात् इति भावः। सम्यक्। कर्तृर्थः तत्र गम्यमानः न स्यात् इति। वर्म इति अस्ति। व्रीवर्ण इति धातोः अन्येभ्योऽपि दृश्यते इति सूत्रद्वारा दृश्यन्ते इति सूत्रद्वारा मनिन् प्रत्यये सति वर्मन् इति शब्दः सिद्धः भवति। सम्यक्। प्रकृतसूत्रेण अत्र नपुंसकलिङ्गता विधीयते। व्याख्याता कथयति अत्र मन् प्रत्ययः श्रूयमाणनकारान्तः सर्वधातुभ्यः मनिन् इति विहितः। चर्मवर्मेति चरादिधातोर्मनिन् प्रत्ययः बाहुलकात् इडभावः अणिमादौ त्विट् तत्र अणिमा महिमा इत्यत्र पश्चात् द्रक्ष्यामः। वर्मशब्दविषये दृष्टं। ततः चर्म इति शब्दः वर्तते, एवं खलु। तत्रापि चरगतिभक्षणयोः इति धातोः तदेव मनिन् इति प्रत्ययः यः उक्तः स एव प्रकृतेपि भवति। व्याख्याता किम् उक्तवान्? सर्वधातुभ्यः मनिन् इति कथयति। अतः चर्मन् इति शब्दः सिद्धः भवति। मन् द्व्यच्को कर्तरि इत्यनेन नपुंसकलिङ्गता च तत्र भवति। ततः द्व्यच्कः किम्? अणिमा महिमा। व्याख्याता कथयति इत्यादौ त्विट् इति नाम इडागमः भवति इति भावः। अत्र नाम वस्तुतः इम्निच् इति प्रत्ययः अत्र भवति। तत्रापि अन्ते मन् इति एव अवशिष्यते। अतः मन्नन्तता प्रकृते वर्तते इति कृत्वा द्व्यच्कः इति ग्रहणसामर्थ्यात् प्रकृतसूत्रे तत्र अणिमन् इति शब्दः महिमन् इति च शब्दः भवति खलु। अत्र नपुंसकलिङ्गता न भवति, अपि तु पुल्लिङ्गता एव भवति। अयम् अणिमा, अयं महिमा इति। ततः अग्रे पृच्छ्यते अकर्तरि किं ददाति इति दाम इति। प्रकृते यः दाधातोः मन् प्रत्ययः विहितः वर्तते सः मन् प्रत्ययः कर्तृर्थे अस्ति, अकर्तृर्थे नास्ति। अतः प्रकृते नपुंसकलिङ्गता न भवति, परन्तु पुल्लिङ्गता भवति इति भावः। दामन् इति यथा राजन् इत्येतस्य राजा इति भवति, तद्वत् दामन् इत्येतस्य दामा इति भवति इति भावः। व्याख्याता कथयति दामेत्यत्रापि सर्वधातुभ्यः मनिन् इत्यनेनैव मनिन्
परं त्वयं विशेषः विशेषं कथयति। कः विशेषः? उणादिप्रत्ययान्तानां संज्ञाशब्दपरत्वेन यादृशी व्युत्पत्तिः यत्रोचिता सा कल्पनीया इति कर्तर्यपि प्रत्ययः सम्भवति इति कथयन्नस्ति एषः। परन्तु अस्माभिः तु तत्र अपिकारः इति यदि उच्यते तर्हि तु अत्र अस्माभिः तु कर्तर्यपि प्रत्ययः सम्भवति, नाम कर्तरि प्रकृते प्रत्ययः वर्तते दामा इत्यत्र, अतः एव सूत्रप्रवृत्तिः न भवति इति तावदेव। अस्तु, ततः अग्रिमं सूत्रम् अत्र वयं पश्यामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति ब्रह्मेति। मूले पश्यामश्चेत् ब्रह्मन् पुंसि च इति। ब्रह्मन् एतदनन्तरं मम पुस्तके पूर्णविरामः दृश्यते, सः अपसारणीयः। अतः तत्र ब्रह्मन् इति प्रथमाविभक्तेः एकवचनान्तं भवति, पुंसि इति सप्तमीविभक्तेः एकवचनान्तं भवति, च इति च अव्ययपदं भवति। प्रकृते मन् व्यच्को कर्तरि इत्यतः मन् इति व्यच्कः इति च अनुवर्तते। नपुंसकम् इति अधिकारः, लिङ्गम् इति च अधिकारस्तु अस्त्येव। सम्यक्। कः अर्थः? मन् प्रत्ययान्तः तत्र द्व्यच्कः शब्दः यः ब्रह्मन् इति अस्ति सः पुल्लिङ्गे अपि भवति, नपुंसकलिङ्गे तु भवत्येव। अयं ब्रह्म, इदं ब्रह्म इत्यस्ति। व्याख्याता कथयति बृंहेर्नोच्यते मनिन् प्रत्ययः प्रकृते भवति इति भावः। सम्यक्। एतावानेव। विशेषः प्रकृते वर्तते। नपुंसकलिङ्गपक्षे ब्रह्म ब्रह्मणि, ब्रह्माणि, पुल्लिङ्गपक्षे ब्रह्म ब्रह्माणो ब्रह्माणः इत्येवं रूपाणि भवन्ति। ततः अग्रिमं सूत्रम् अत्र पठामः। असन्तोऽधिकः इति भवति अग्रिमं सूत्रं। तत्र असन्तः इति प्रथमाविभक्तेः एकवचनान्तं भवति, व्यच्कः इत्यपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। अस अन्ते यस्य सः असन्तः, द्वौ अचौ यस्य सः द्व्यच्कः। सम्यक्। बहुव्रीहिः भवति। अस्प्रत्ययान्तः शब्दः यः द्व्यच्कः वर्तते सः नपुंसकलिङ्गे भवति इति सूत्रस्य अर्थः। व्याख्याता कथयति सर्वधातुभ्यो सुन् इति विहितः असुन्, तस्य असुनः येषु अनुवृत्तिः तदन्ताः अपि बोध्याः। एवं खलु। चन्देर्मोडिति इति विहितासुन् प्रत्ययान्तः चन्द्रमसशब्दः अपि असुन्नन्तः कृतग्रहणगतिकारपूर्वस्यापि ग्रहणात् एवम् अप्सरशब्दोऽपि अस्तु। सम्यक्। उदाहरणानि पश्यामः। यशः मनः तपः, द्व्यच्कः किं चन्द्रमाः। अस्तु, यशः मनः तपः इत्यत्र यशः इत्यत्र अशु व्याप्तौ इति धातोः अशेर्देवने युट् चैत्यनेन असुन्नपि भवति, युडागमोऽपि भवति। पूर्वं शब्दः साधितः अस्ति। मनः, मन् धातोः सर्वधातुभ्यो सुन् इत्यनेन असुन् प्रत्यये सति मनस् इति सिद्धं भवति। तपः, तत्र तपसन्तापे इति धातोः असुन् प्रत्यये सति तपः इति सिद्धं भवति। अतः असन्तत्वात् एते नपुंसकलिङ्गे प्रकृतसूत्रेण भवन्ति। एवं खलु। तत्र चन्द्रं माने इति धातोः चन्द्र इति उपपदे सति तत्र चन्द्रो मोडित् इति असि प्रत्ययः। व्याख्यात्रा उक्तं खलु, एतत् सर्वं पूर्वं पठितम् एव वर्तते। द्व्यच्कः शब्दः अयं नास्ति, बफच्कः वर्तते इति कृत्वा प्रकृते तत्र नपुंसकलिङ्गता न भवति, अपि तु पुल्लिङ्गता एव भवति। चन्द्रमाः, चन्द्रमसौ, चन्द्रमसः एव। समीचीनम्। अप्सरशब्दविषयेपि व्याख्याता उक्तवान् एव अस्ति। मूले सूत्रं वयमादौ पठामः। सूत्रं भवति अप्सराः स्त्रियाम् इति। तत्र अप्सराः इति प्रथमाविभक्तेः एकवचने भवति, स्त्रियाम् इति सप्तमीविभक्तेः एकवचने भवन्ति। एताः अप्सरसः। सम्यक्। प्रायेण अयं बहुवचनान्तः अप्सरस् शब्दः बहुवचने प्रयुज्यते। सम्यक्। अद्भ्यः सरन्ति अपपूर्वकात् सृधातोः सर्तेरपूर्वपदादसिः ते उणासूत्रद्वारा असि प्रत्ययः भवति। अप्सरस्, अप्सराः, अप्सराः, अप्सरसौ, अप्सरसः इति
रूपाणि भवितुम् अर्हन्ति, परन्तु प्रयोगः बहुवचने दृश्यते इति ग्रन्थकारस्य अभिप्रायः। अग्रे सूत्रं वर्तते त्रान्तः इति। व्याख्याता अपि कथयति त्रान्तः अत्र प्रत्ययान्तः नपुंसकः स्यात्, नपुंसकलिङ्गे भवति इति भावः। ततः उदाह्रियते तत्र पत्रं छत्रम् इति त्र अन्ते यस्य सः इति विग्रहः ज्ञातः खलु। तर्हि ततः तत्र अग्रे उच्यते व्याख्याता कथयति सर्वधातुभ्यष्ट्रन् इति त्रन् प्रत्ययः नकारानुबन्धक इति अस्ति। सम्यक्। तर्हि पतधातोः त्रन्, ष्ट्रनः तत्र त्र इत्येव अवशिष्यते। षकारसितसंज्ञा भवति, तन्निमित्तकं ष्टुत्वमपि तत्र नावशिष्यते। अतः प्रकृते नपुंसकलिङ्गता भवति पत्रं छत्रम् इति। वस्तुतः अग्रे पत्रपात्र वित्रसूत्रच्छत्राः पुंसि च इति उभयलिङ्गत्वं वक्ष्यते। अतः पत्रशब्दस्य अत्र उदाहरणकथनं तथा युज्यते वा इति द्रष्टव्यं। बहु नाम छत्रमिति तु भवत्येव खलु, छाद्यते अनेन छदधातोः ष्ट्रन् प्रत्यये सति छत्रम् इति सिद्ध्यति। सम्यक्। वस्तुतः अत्र तकारद्वयं भवेत्, पत्र छत्र एवं खलु, परन्तु उदाहरणेषु तथा एकतकारता एव दृश्यते, सा चिन्तनीया भवतु इति अयमत्र विशेषः भवति। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति यात्रा मात्रा मूले अस्ति खलु, यात्रा मात्रा भस्त्रा दंष्ट्रा वर्त्राः स्त्रियामेव इत्युच्यते। यात्रा मात्रा भस्त्रा दंष्टा वर्त्रा एते शब्दाः स्त्रियामेव, स्त्रीलिङ्गे एव भवन्ति इति भावः। सम्यक्। नाम त्रान्तः इत्येतस्य अपवादत्वम् अत्र भवति इति। या प्रापणेति धातोः हुमाया शुभसिभ्यस्त्रन् कथयन् अस्ति खलु व्याख्याता। हुयाम, हुमाया इति न हुयाम इति विहितस्त्रन् प्रत्ययोऽपि ग्रहणेन गृह्यते इति नपुंसकत्वे प्राप्ते अयमारम्भः। एवकारः न्यायसिद्धबाध्यबाधकभावानुवादकः। नाम अत्र तत्र उच्यते खलु न्यायसिद्धः, न्यायः अस्ति खलु कः, येन न प्राप्ते यो विधिरारभ्यते स तस्य अपवादः। अतः तस्य अनुवादकः एव शब्दः प्रकृते वर्तते इति भावः। बाध्यबाधकभावानुवादकः एव शब्दः वर्तते, विशेषेण तस्य भिन्नं प्रयोजनं किमपि नास्ति इति भावः। समीचीनं। तर्हि यात्रा इत्यत्र या प्रापणे धातोः त्रन् प्रत्ययः उक्तः एव, मात्रा इत्यत्रापि हुयामेत्यादिसूत्रद्वारा त्रन् प्रत्ययः भवति। भस्त्रा इत्यत्रापि तत्र भस धातोः हुयामेत्यादिसूत्रद्वारा त्रन् प्रत्ययः भवति। द्रष्ट्रा इत्यत्र दंशदशने इति धातोः सर्वधातुभ्यष्ट्रन् इत्यनेन ष्ट्रन् प्रत्ययः सति तत्र शब्दः सिद्धः भवति। वर्त्रा इत्यत्र व्रीवर्णेति धातोः ङीश्चित् इत्यनेन अत्रन् प्रत्ययः सति शब्दः सिद्धः भवति। सर्वत्रापि अदन्तलक्षणः टाप् अपि अवगन्तव्यः, सर्वत्र अदन्तलक्षणश्टाप् अपि अवगन्तव्यः इति। अतः यात्रा मात्रा भस्त्रा दंष्ट्रा वर्त्राः स्त्रियामेव इति अत्र अर्थः द्रष्टव्यः इति उदाहरणानि अत्र अवगन्तव्यानि। नाम स्त्रीलिङ्गता अस्ति, नपुंसकलिङ्गतायाः अपवादभूता तावदेव। ततः अग्रिमं सूत्रं पठनीयं। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। भृत्रा मित्र, तत्र मूले उक्तं भृत्रा मित्र छात्र पुत्र मंत्र वृत्र मेढ्रोष्ट्राः पुंसि एते शब्दाः अत्र प्रत्ययान्ताः सन्ति यदि तर्हि अपि पुल्लिङ्गे वर्तन्ते। सम्यक्। भृत्रादीनाम् इतरेतरयोगद्वन्द्वः भवति। तदेव भृत्र अमित्र छात्र पुत्र मंत्र वृत्र मेढ्र उष्ट्र एते शब्दाः अत्र भवन्ति।
किमुक्तं मूले अयं भर्त्रः ततश्च मित्रशब्दः अपि अत्र पठितः खलु सत्यम् आं तर्हि व्याख्याता किं कथयति पूर्वस्यापवादः अस्तु त्रान्तः इत्येतस्य अयमपवादः भवति इति पूर्वस्य नाम अव्यवहितपूर्वत्वं चेत् तर्हि तत्र तु यात्रा मात्रा इति अस्ति तस्य न त्रान्तः इत्येतस्य अपवादः अत्र भवति इति चिन्तयामि तदेव सर्वेषाम् अन्ते त्र इति अस्ति इति कृत्वा पश्यामः तत्र डुभ्रियधारणपोषणयोति धातोः बाहुलकात् त्रप्रत्ययः इति भृतृशब्दः सिद्धः भवति शब्दविषये कथयति न मित्रम् अमित्रः मित्र इति शब्दः नास्ति अमित्र इति शब्दः भवति तस्य मित्राणि अमित्रास्ते इति माघः प्रयोगः अपि दर्श्यते ततः अग्रे स्याताम् अमित्रौ मित्रे चेति च मित्र इति शब्दे मिमिदास्नेहने इति धातोः अमिचि मिदि इत्यादि उणादिसूत्रद्वारा क्तप्रत्ययः भवति मित्र इति सिद्धे तत्र द्वाराग्रस्फारे इत्यादि सूत्रद्वारा पूर्वं सूत्रं पठितं खलु तेन नपुंसकलिङ्गत्वं भवति परन्तु न मित्रम् इति विग्रहे नैतत्पुरुषसमासे नाम शत्रुवाचकत्वे गम्यमाने अमित्रम् इति न पुंलिङ्गता एव भवति अमित्रः इति व्यवहारः कर्तव्यः इति भावः सम्यक् तत्र माघप्रयोगः नाम प्रयोगाः दर्शिताः सन्ति तस्य मित्राणि अमित्रास्ते तस्य मित्राणि यानि सन्ति ताः अमित्राः वर्तन्ते इति माघः स्याताम् अमित्रौ मित्रे च इति अमित्रौ यौ स्तः तौ मित्रे स्याताम् इति पश्यन्तु तर्हि मित्रमिति नपुंसकलिङ्गे तत्र नया समासः चेत् पुल्लिङ्गता भवति इति विशेषः वर्तते अग्रिमविचारं प्रति व्याख्याता इङ्गितं करोति यत्विति मूले उक्ता खलु पङ्क्तिः किं यत्तु द्विषो मित्रे इति सूत्रेण हरदत्तेन उक्तम् अमेर्द्विषत् इत्यौणादिक इत्रच अमेरमित्रं मित्रस्य व्यथयेत्यादौ मध्योदात्तस्तु चिन्त्यः नै समासोऽप्येवं परलिङ्गतापि स्यादिति तु तत्र दोषान्तरमिति प्रकृतसूत्रपर्यालोचनमूलकं स्वरदोषोद्भावनमपि नयोजरमरं मित्रमृता इति षाष्ठसूत्रास्मरणमूलकम् इति दिक् उच्यते किं कथयति नाम अत्र हरदत्तविचारम् आदौ उक्तवान् यत्तु इत्यतः आरभ्य नाम प्रकृते तत्र अमेर्द्विषत् इति तत्र हरदत्तः कथयति नाम अमित्रशब्दः कथं सिद्धः इति अमगत्यादिषु इति धातोः अमेर्द्विषति चित् इति सूत्रद्वारा इत्रचिति प्रत्ययः भवति अतः ततः अमेरमित्रम् इति तेन उक्तं वर्तते सम्यक् तत्सम्यक् ततः अग्रे सः उक्तवान् मित्रस्य व्यथया इत्यादौ मध्योदात्तस्तु चिन्त्यः व्यथयेत् मित्रस्य व्यथयेत् इत्यादौ नाम इत्यादिषु प्रयोगेषु मध्योदात्तविधानम् उक्तं वर्तते तत् चिन्त्यं वर्तते नाम तस्य औचित्यं नास्ति इति भावः नै समासेऽप्येवम् एवं खलु नै समासः अत्र यदि अङ्गीक्रियेत तदापि एषा समस्या अस्ति एव नाम मध्योदात्तता अत्र न भवति इति भावः एवं खलु तत्र पर्वल्लिङ्गतापि स्यात् इति नाम तत्र पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः एतेन सूत्रेण तत्र परपदस्य लिङ्गं भवति खलु अतः अमित्रम् इति भविष्यति अमित्रः इति प्रयोगः तु न भविष्यति स्यादिति दोषान्तरमिति एवं खलु तत् प्रकृतसूत्रापर्यालोचनमूलकम् नाम तत्सर्वम् एतत् सः यदुक्तवान् तद् प्रकृतसूत्रपर्यालोचन किमुक्तवान् तत्
सूत्रापर्यालोचनमूलकं नाम अस्य सूत्रस्य सम्यक्तया पर्यालोचनं हरदत्तेन न कृतं वर्तते इति भावः। एवं खलु इति अस्ति। नाम सम्यक्तया सः न पठितवान्, अत्र सम्यक्तया विचारणं न कृतवान् अत्र। तेन इतोपि अत्र सम्यक्तया पर्यालोचनं कर्तव्यमासीत्। प्रकृतसूत्रे यत् सूत्रम् अधुना अस्माभिः पठ्यमानं वर्तते भृत्रामित्र इति। नाम अत्र सूत्रे साक्षात् पुल्लिङ्गता उक्ता एव अस्ति खलु, कथं सः तथा प्रतिपादयति इति भावः। तत्र अं धातोः इत्र च प्रत्ययः स्यात् भवतु नाम, अथवा प्रकारान्तरेण वा मित्रशब्दः सिद्धः भवतु नाम। नये समासे तत्र प्रकृतसूत्रेण साक्षात् पुल्लिङ्गता उक्ता एव वर्तते न वा। तत्र अग्रे च किं कथयन्नस्ति नाम स्वरदोषोद्भावनमपि, नाम तत्र स्वरदोषस्य उद्भावनमपि कृतवान् अस्ति कः, हरदत्तमहोदयः। तत्र मध्योदात्ततापत्तिरूपः स्वरदोषः तेन उद्भावितः वर्तते हरदत्ताचार्येण। कथयति स्वरदोषोद्भावनमपि नयोजरमित्रमृताः पुंसि च। एवं खलु, नाम नयः परतः जरशब्दः, मरशब्दः, मित्रशब्दः च यः वर्तते सः आद्युदात्ततां भजते, अपि च पुंसि च भवति इति षाष्ठसूत्रास्मरणमूलकमिति दिक्। नाम तत्र षाष्ठम् इदं यत् सूत्रं वर्तते नयोजरमरमित्रमृता इत्येतस्य सम्यक्तया स्मरणं न कृतवान् हरदत्ताचार्यः इति हरदत्तस्य खण्डनं वर्तते। व्याख्याता किं कथयति पश्यामः। यत्विति दोषान्तरम् इत्यन्ताः तदुक्तिः मध्योदात्तः मकारेकारस्य प्रत्ययाद्युदात्तत्वेन मध्योदात्त इति तद्भावः चिन्त्यति चित्तस्य सत्त्वात्। ननु अमित्रशब्दः नेत्रन्तः न इत्रन्तः, किन्तु अमिचमि इति धातुविहितक्रान्तमित्रशब्देन नयः समासे सति सिद्धः इत्याह। नञ् समासेऽप्येवमेव अन्तोदात्तीत्यर्थः। पर्वल्लिङ्गतेति एवं सति नपुंसकं स्यात् हरदत्तोक्तं दूषयति तत्प्रकृतेत्यादिना। नयोजरमरेति यदि तु न मित्रम् अमित्र इति नञ्समासस्तदा न नयोजरमित्र इत्यस्य प्राप्तिः तस्य बहुव्रीहिसमासे प्रवृत्तेरिति बोध्यम् इति अत्र हरदत्तमहोदयस्य प्रमादाम् उद्घाट्य हैलैट् कृत्वा नाम प्रकाश्य अत्र उपस्थापितवान् अस्ति अयम् अस्माकं दीक्षितमहोदयः। समीचीनं भवतु। नाम एतेन अस्माकम् अध्येतॄणां कृते अपि कश्चन तत्र मार्गः वा अथवा एतादृशचिन्तनप्रकारः वा अथवा पर्यालोचनाय तत्र समयः लब्धः भवति इति। तर्हि एतादृशवादविवादः अथवा तर्कण अथवा तर्कः अथवा कस्यचित् अभावस्य कथनं प्राक्तनाचार्येषु अपि आसन्नेव, तर्हि मिथः वयमपि स्वस्य दोषान् अपाकर्तुं शक्नुमः। तस्य मिथः अन्यस्य अनादरभावः इति तु तथा न। यतः तस्य हरदत्तस्य मतानि अन्यत्रापि स्वीक्रियन्ते। यथा उपशब्दस्य द्विवचनम् अस्ति नास्ति इति कैयटस्य मतम् अथवा तत्र कैयटमतं किं हरदत्तमतं किम् इति सर्वं तत्र स्वीक्रियते खलु। अतः यथा तेपि महान्तः विद्वांसः महान् श्रमः तैः कश्चन तत्र कृतः भवति इति। अस्तु, एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना अस्माभिः अत्र पठनीयं वर्तते, परन्तु ततः पूर्वमत्र अन्ये ये शब्दाः भृत्रादयः पठिताः वर्तन्ते तेषां प्रकृतिप्रत्ययविभागमपि वयं पश्यामः। मित्रशब्दविषये चर्चा जाता। छात्र इति शब्दः वर्तते। तत्र छद अपवारणे इति ण्यन्ताद्धातोः सर्वधातुभ्यः ष्ट्रन् इति ष्ट्रन् प्रत्यये सति छात्र इति शब्दः सिद्धः भवति। इस्मन्त्रन् क्विषु च इति तत्र पुनः तत्र ह्रस्वः भवति। छत्रशब्दः आदौ निर्मितः भवति। छत्रादिभ्यो णः इत्यनेन णप्रत्ययसि पुनः छात्र इति शब्दः सिद्धः भवति। प्रकृतसूत्रेण पुल्लिङ्गता भवति। पुत्र इत्यत्र तु पुनादिकुलमिति विग्रहे पूयपवन इति धातोः पूवो ह्रस्वश्च इति सूत्रद्वारा क्त्र कः प्रत्ययः क्त्रः इति क्त्रप्रत्ययः इति पुत्र शब्दः सिद्धः भवति। ततः मन्त्रः इत्यत्र
मन्त्र इति धातोः अकर्तृचकारके संज्ञायाम् इत्यनेन घञ् प्रत्यये सति मन्त्र इति शब्दः सिद्धः भवति। ततः वृतुवर्तने इति धातोः स्फायितञ्चि इत्यादि सूत्रद्वारा रक् प्रत्यये सति तत्र वृत्रः इति शब्दः सिद्धः भवति। मेढ्र इति मिहसेचन धातोः ताम्निषसयुयुज् इति सूत्रद्वारा ष्ट्रन् प्रत्यये सति ततः ढत्वादिकं कृत्वा ढत्वं धत्वं ढलोपादिकं कृत्वा मेढ्रशब्दः सिद्धः भवति। उष्ट्रः इति उषदाः इति धातोः उशिखनिभ्याङ्कितेन ष्ट्रन् प्रत्यये सति उष्ट्रशब्दः च सिद्धः भवति। पुल्लिङ्गे ते सर्वेपि शब्दाः भवन्ति इति च न विस्मर्तव्यम्। ततः अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति पत्रपात्रपवित्रसूत्रच्छत्राः पुंसि च इति अस्ति। पत्रादीनाम् इतरेतरयोगद्वन्द्वः भवति। प्रथमे पदे सूत्रे पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र नाम एते शब्दाः नाम अत्र तदेव क्रान्तः इत्यपेन वर्तते, नपुंसकमित्यपेन वर्तते, लिङ्गमित्यपेन वर्तते। सूत्रार्थः भवति एते पत्रादयः शब्दाः ये वर्तन्ते ते पुंसि च नाम नपुंसकलिङ्गे तु भवन्त्येव, पुल्लिङ्गे अपि भवन्ति। पत्र इति पत्रिकतु इति धातोः सर्वधातुभ्यः ष्ट्रन् इति ष्ट्रन् प्रत्ययः इति पत्रशब्दः सिद्धः भवति। ततः पापान इति धातोः सर्वधातुभ्यः ष्ट्रन् इति ष्ट्रनि सति पात्र इति शब्दः सिद्धः भवति। पवित्र इति पुङ् पवने इति धातोः अशित्रादिभ्यः इत्रोत्रौ इत्यनेन इत्रशब्दे सति पवित्रशब्दः सिद्धः भवति। सूत्रवेष्टने धातोः पचाद्यचि सति सूत्र इति शब्दः सिद्धः भवति। छाद इति छत्र इति छाद इति इत्येतस्मिन् अर्थे छद अपवारणे धातोः तत्र ण्यन्तात् सर्वधातुभ्यः ष्ट्रन् इति छत्र इति शब्दः सिद्धः भवति। इस्मन्त्रन्कुश इत्यनेन ह्रस्वः भवति उपधा आकारस्य। सर्वेषामपि येषान्तरान्तानां शब्दानां पुल्लिङ्गत्वमपि भवति। प्रकृतसूत्रेण नपुंसकलिङ्गत्वमपि भवति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अत्र वयं पठामः। तत्र व्याख्याता किं कथयति कुसुमाभिधायित्वेति। अस्तु तद् यत्र आगमिष्यति तत्र पश्यामः। सूत्रमादौ पठामः। बलकुसुमशुल्बपत्तनरणाभिधानानि। सम्यक्। अत्र बलकुसुमशुल्बपत्तन रण एतेषाम् इतरेतरयोगद्वन्द्वः भवति। नपुंसकं लिङ्गम् इति अधिकारद्वयमत्र सम्बध्यते। तत्र एते शब्दाः नपुंसकलिङ्गे भवन्ति इत्यर्थः। बलप्राणने इति धातोः बलसंवरणे इति धातोः पचाद्यचि सति बलशब्दः सिद्धः भवति। कुसुमम् इति कुससंश्लेषण इति धातोः कुसेरम्भो मेदेताः इति सूत्रद्वारा ऊम् प्रत्यये सति कुसुम इति शब्दः सिद्धः भवति। शुल्ब इति शरगतौ इति धातोः उल्बादेश्च इत्यनेन बन् प्रत्यये सति शुल्बशब्दः सिद्धः भवति। पत्तन इति पत्लुगतौ इति धातोः विपतिभ्यां तनन् इति सूत्रद्वारा तनन् इति प्रत्यये सति पत्तन शब्दः सिद्धः भवति। रणम् इति रणशब्दे इति धातोः पचाद्यचि सति शब्दः सिद्धः भवति इति अत्र अस्ति कश्चन विशेषः। बलं वीर्यम् इति मूले उक्तं वर्तते। एकस्य नाम अर्थः उक्तः वर्तते। नाम एतदभिधानानि नाम अस्मिन् ये शब्दाः अत्र परिगणिताः तस्मिन् अर्थे ये अन्ये शब्दाः वर्तन्ते तेपि नपुंसकलिङ्गे भवन्ति। यथा रणं युद्धं, पत्तनम् इत्यस्य अन्यत् अभिधानशब्दः नाम पत्तनवाचकशब्दः नगरं, शुल्बम् इत्यस्य द्रष्टव्यं कांस्यम् इति वा स्यात्। ततः कुसुमम् अस्य पुष्पम् इति भवति। बलं वीर्यम् इति च भवति। अन्यानि उदाहरणानि न दत्तानि तानि अपि अत्र यथा यथम् अवगन्तव्यानि। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। सूत्रं भवति पद्मकमलोत्पलानि पुंसि च इति। सम्यक्। तत्र पद्मकमलोत्पलानि इति प्रथमाविभक्तेः बहुवचनान्तम् इदं भवति।
पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र पद्मादीनाम् अत्र इतरेतरयोगद्वन्द्वः भवति। नपुंसकं लिङ्गम् इति च अनुवर्तते। तत्र मूले एव उच्यते किं पद्मादयः शब्दाः कुसुमाभिधायित्वेऽपि द्विलिङ्गाः स्युः इति। एवं खलु किमुक्तं कुसुमाभिधायित्वे अपि एवं खलु प्राक्तनसूत्रेण नपुंसकलिङ्गता एव प्राप्ता, परन्तु प्रकृते पुल्लिङ्गता अपि भवति नपुंसकलिङ्गता अपि भवति इति भावः। अमरोऽप्याः वा पुंसि पद्मनलिनम् इति। एवञ्च अर्धर्चादिसूत्रे तु जलजे पद्मं नपुंसकमेव इति वृत्तिग्रन्थः मतान्तरेण नेयः इति उच्यते। एवं खलु नाम तन्मतान्तरं भवति, अन्येषां मते अस्ति इति तत्र व्याख्यानं कर्तव्यमिति उच्यते। एवं खलु। अस्तु, तर्हि प्रथमः शब्दः अत्र पद्म, द्वितीयः कमल, तृतीयः उत्पल इति। एवं खलु। पदगतौ इति धातोः अर्तिस्तुसु इत्यादि सूत्रद्वारा मन् प्रत्यये सति पद्म इति शब्दः सिद्धः भवति। कमल इति कम् अलति इति क उपपदे सति अलधातोः मूलविभुजादिभ्यः कः इत्यनेन कत् प्रत्यये सति कमलशब्दः सिद्धः भवति। ताताः उत्पल इति उत्पूर्वकात् पलधातोः पचाद्यचि सति उत्पल इति शब्दः च सिद्धः भवति इति एतावान् विशेषः प्रकृते वर्तते। एवं खलु। कुसुमाभिधायित्वेऽपि अत्र व्याख्याता कथयति। वस्तुतः कुसुमाभिधायित्वेऽपि इत्यर्थः। यदि तु कुसुमविशेषाविधायकोऽयं न तु कुसुमशब्दशक्यतावच्छेदकावच्छिन्नशक्तः इति विभाव्यते, तदा तत्पूर्वमेव उभयलिङ्गत्वाभिधानमिति मतान्तरेण जलजशब्दस्य जलजातकुसुमान्तराभिधायकत्वम् इति अभिप्रायकमतान्तरेण इत्यर्थः। तद् अर्धर्चादिति पङ्क्तिविषये उक्तवान् अस्ति इति। किं पुनः एकवारं व्याख्यातुः न्यायशैल्या विद्यमानां पङ्क्तिं पठामः। कुसुमाभिधायित्वेति वस्तुतः कुसुमाभिधायित्वे अपि इत्यर्थः इति कथयन् अस्ति। यदि तु कुसुमविशेषाविधायकोऽयं न तु कुसुमशब्दशक्यतावच्छेदकावच्छिन्नशक्तः इति विभाव्यते, तदा तत्पूर्वम् एव उभयलिङ्गत्वाभिधानमिति। पूर्वमेव प्राक्तनसूत्रेण वा इति विवक्षितं स्यात् वा लिङ्गत्वाभिधानमिति। नाम व्याख्यातुः अत्र अभिप्रायः वर्तते। नाम कुसुमाभिधायित्वेति इत्यस्य अर्थः स्वीकर्तव्यः कुसुमाभिधायित्वे अपि इति। तदनन्तरं सः कथयति यदि तु कुसुमविशेषाभिधायकोऽयं शब्दः अयम् एवं खलु। तत्र पद्मादिः शब्दः पद्मादयः ये शब्दाः वर्तन्ते न तु कुसुमशब्दशक्यतावच्छेदकावच्छिन्नशक्तः इति अर्थद्वयभेदपुरस्सरम् अत्र चिन्तनं कुर्वन् अस्ति इति विभाव्यते। यदि एवं रीत्या यदि विभाव्यते, एवं चिन्त्यते यदि, तदा त्वपूर्वमेव तदा अपूर्वम् एव उभयलिङ्गत्वाभिधानम् इति। नाम अपूर्वमेव, नाम इतः पूर्वमत्र उभयलिङ्गता न जाता वर्तते इति अवगन्तव्यम् इति भावः इति व्याख्यातुः अत्र चिन्तनं वर्तते। मतान्तरेण जलजशब्दस्य जलजातकुसुमान्तराविधायकत्वम् इति अभिप्रायकमतान्तरेण इत्यर्थः। अस्तु, तद् अर्धर्चादिगणे वाक्यस्य अत्र समन्वयनं कृतवान् ग्रन्थकारः इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पश्यामः। अग्रे सूत्रं भवति आहवसङ्ग्रामौ पुंसि इति। तत्र आहवसङ्ग्रामौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र रणाविधाने वाच्ये आहवशब्दः सङ्ग्रामशब्दः च पुल्लिङ्गे भवति इति।
व्याख्याता कथयति एतयोः युद्धाविधायकत्वान् नपुंसकत्वे प्राप्ते एवम् आदिशब्दोऽपि आदिस्त्रियां तत्तु अग्रे वर्तते अग्रिमसूत्रविषये कथयन्नस्ति तर्हि नपुंसकाविधानत्वे तत्र नाम किमुक्तम् एतयोः युद्धाविधायकत्वान् नपुंसकत्वे प्राप्तं युद्धाविधायकत्वम् एतेषां वर्तते अतः नपुंसकत्वं प्राप्तं भवति इति युद्धशब्दः नपुंसकलिङ्गे लिङ्गी खलु अतः परन्तु केन सूत्रेण इति तु नोक्तवान् तद् द्रष्टव्यं पुल्लिङ्गे भवति आहवः सङ्ग्रामः इत्युच्यते ततः आजिस्त्रियामेव एवम् आजिशब्दोऽपि इत्यपि उक्तं खलु न वा अतः आदिशब्दः यः वर्तते आमामां तत्र आहवसङ्ग्रामो इत्यत्र केन नाम तत्र नपुंसकता प्राप्ता भवति इति चेत् बलकुसुमशुल्बपत्तनरणाभिधानानि तेन सम्यक् इति अत्र अवधानं कर्तव्यम् आजिः स्त्रियामेव आजिः इत्यत्रापि तथैव एवं खलु अत्रापि तदेव बलशुल्वेति सूत्रद्वारा नपुंसकता प्राप्ता भवति परन्तु स्त्रीलिङ्गता एव प्रकृते भवति इति च अवगन्तव्यं बलकुसुमे इत्यादि अजगतो इति धातोः इणजादिभ्यः वक्तव्याः इति सूत्रद्वारा इणप्रत्ययः भवति उदावृद्धिं विधाय आजि इति शब्दः निर्मितः भवति युद्धवाचकः अयं शब्दः स्त्रीलिङ्गे भवति सम्यक् इति विशेषः ततः फलजातिरिति इति व्याख्याता इङ्गितं करोति फलजातिवाचिशब्दः नपुंसकं स्यात् आदिशब्दः फलजातिवाचकोऽपि वर्तते तत्र कथयति फलोपादानात् वृक्षपरस्य आमलकीशब्दस्य स्त्रीत्वे नक्षतिः सम्यक् इति कथयति फालजातिवाचिशब्दः नपुंसकं स्यात् सूत्रमेव खलु इदं क्षन्तव्यः मया सूत्रं द्रष्टुं न शक्तवान् सूत्रमस्ति अग्रिमं फलजातिः इत्युच्यते फलानां जातिः फलजातिः इति तर्हि तत्र फलजातिवाचिशब्दः नपुंसकं स्यात् आमलकम् आम्रम् इति उच्यते इति उदाह्रियते एवं खलु तत्र आमलक्याः फलम् आमलकं नित्यं दशरादिभ्यः इत्यनेन मैट् इति प्रत्ययः भवति फले लुक् इत्यनेन तस्य लुक् भवति आमलकशब्दः सिद्धः भवति आम्रम् इति तु अमगत्यादिषु इति धातोः अमितम्योर्दीर्घश्च इत्यनेन सूत्रेण रक् प्रत्ययः भवति धातोः दीर्घश्च भवति आम्रशब्दः सिद्धः भवति नपुंसकलिङ्गता च प्रकृतसूत्रेण भवति यतः नपुंसकं लिङ्गम् इति अधिकारद्वयमत्र अनुवर्तते व्याख्याता किम् उक्तवान् फलोपादानात् वृक्षपरस्य आमलकीशब्दस्य स्त्रीत्वेपि न क्षतिः नाम वृक्षः चेत् आमलकी इति स्त्रीत्वे भवितुमर्हति यतः वृक्षः न फलम् एवं खलु फलं फलमेव फलं न वृक्षः च सम्यक् इति अयमस्ति अत्र विशेषः हरीतकी इति अग्रिमसूत्रस्य उदाहरणं प्रति व्याख्याता इङ्गितं कुर्वन्नस्ति तदर्थम् अग्रिमसूत्रस्य आरम्भं कुर्मः वृक्षजातिः स्त्रियामेव इत्यस्ति सूत्रमग्रे वृक्षजातिः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति स्त्रियाम् इति सप्तमीविभक्तेः एकवचनान्तं भवति एव इति अव्ययं भवति लिङ्गम् इति अनुवर्तते वृक्षाणां जातिः वृक्षजातिः स्त्रियाम् इति सप्तम्यन्तम् उक्तं खलु आम् एव इति अव्ययं कः अर्थः नाम वृक्षजातिवाचकः शब्दः यः भवति सः स्त्रीलिङ्गे एव भवति इति भावः क्वचित् एव इदं हरितकी इति उक्तवान् न सर्वत्रैव इदं सर्वेषाम् इति नास्ति हरितकी इति भवति तत्र हरिम् इता इति विग्रहे हरिं नाम पीतवर्णं फलम् इता प्राप्ता इति हरि उपपदे इणगतो इति धातोः क्तप्रत्ययः भवति हरि इत हरीत ततः संज्ञायाङ्कन् इत्यनेन कनिसति हरीतका खलु षड्गौरादिभ्यश्च इत्यनेन ङीषि सति हरीतकी इति शब्दः सिद्धः भवति व्याख्याता कथयति हरितकीति हरीतक्याः फलानि हरीतक्यः हरीतक्यादिषु व्यक्तिः इति स्त्रीत्वाभिधानात् हरीतकी इत्येतद्विषये कथयन्नस्ति हरितक्याः फलानि हरीतक्यः भवति सम्यक्
नाम तत्र फले लुक् इत्यनेन लुक् अवगन्तव्यः। हरितक्याः फलानि इत्येतस्मिन् अर्थे एवं खलु। मयट् भवेत् तत्र नित्यं वृद्धशरादिभ्यः इत्यनेन तत् फले लुक् इति फले तेन लुक् स्यात्। परन्तु हरीतकी इति तु वृक्षजातिविशेषवाचकः शब्दः मूलयः प्रदत्तः, तत्र तु स्त्रीत्वम् एव। परन्तु क्वाचित्की एषा व्यवस्था न तु सार्वत्रिकी इति भावः। सम्यक्। ततः अग्रिमं सूत्रं पश्यामः। विजयत् जगत् सकृत् शकन् पृषत् शकृत् यकृत् उदश्वितः। एते क्लीबन्ता, एते क्लीबाः स्युः। नाम कति शब्दाः सन्ति अत्र? वियत् जगत् सकृत् शकन् पृषत् शकृत् यकृत् उदश्वित्, एते 8 शब्दाः वर्तन्ते। एते शब्दाः क्लीबाः नपुंसकलिङ्गे भवन्ति इति भावः। तर्हि तत्र वियत् इति वियच्छति विपूर्वकात् यमधातोः अन्येभ्योऽपि दृश्यते इति क्विप् प्रत्यये सति अयं शब्दः सिद्धः भवति। गमः क्वौ इति सूत्रे गमादीनामिति वक्तमिति वार्तिकेन अनुनासिकस्य मकारस्य लोपः च अत्र अवगन्तव्यः। ह्रस्वस्य प्रतिकृतितुक् इत्यनेन तुगागमे सति वियत् शब्दः सिद्धः भवति। जगत् इति गच्छति निरन्तरमित्यर्थे। गम्लगतौ इति धातोः उणादिसूत्रद्वारा वर्तमाने पृषद्बृहन् इति धातोः शत्रुप्रत्ययान्तः शब्दः अयं निपात्यते। बाहुलकात् जग इति आदेशः च प्रकृतेः भवति। जगत् इति सिद्ध्यति। सकृत् इति ततः सकृत् इति एकस्य सकृच्च इति अष्टाध्याय्यां सूत्रं वर्तते खलु। तत् एक इत्येतस्य स्थाने सकृत् इति प्रत्ययः, सकृत् इति आदेशः कृत्वसुजः अर्थे निपात्यते। सम्यक्। एते ततः सकृत् शकन् इति अस्ति खलु। तत्र अत्रापि कश्चन शकन् इति धातु इति शब्दे शक धातुः अकन् प्रत्ययः अथवा औणादिकः कश्चन प्रत्ययः कल्पयितुं शक्यः। पृषत् इत्यत्र पृषुसेचन इति धातोः वर्तमाने पृषत् बृहद् इत्यादि सूत्रद्वारा शत्रुप्रत्ययान्तः शब्दः अयं निपातितः इति अवगन्तव्यः। शकृत् इति शक्लुगतौ इति धातोः शके ऋतन् इत्यनेन रितिन् इति प्रत्यये सति शकृत् इति सिद्धं भवति। यकृत् इत्यत्र यमोपरम इति धातोः सम्पदादिभ्यः क्विप् इत्यनेन क्विप् गमादिनामिति वक्तव्यमिति तत्र अनुनासिकलोपः भवति। य इत्येव अवशिष्यते। ततः यं करोति, यं नाम संयमं करोति इत्यर्थे। तत्र य इति उपपदे सति कृ इति धातोः क्विप् सर्वलोपः तुक् यकृत् इति सिद्धः भवति प्रयोगः। उदश्वित् इति उदकेन श्वयति, वर्धते, एवं खलु। तत्र उदक् इति उपपदे सति श्वी इति धातोः क्विप् च इत्यनेन क्विप् भवति। उदकस्य उदसंज्ञायाम् इत्यनेन उदक इत्येतस्य स्थाने उद इति आदेशः भवति। उदश्वित् इति तत्र अयं प्रयोगः सिद्धः भवति इति अयमत्र विशेषः। अग्रिमं सूत्रम् आरभामहे, पठामः। तत्र मूले दृश्यते नवनीतावतानानृतामृतनिमित्त व्रतरजतवृत्तफलितानि एवं भवति सूत्रम्। नवनीत अवतान अनृत अमृत निमित्त वित्त चित्त पित्त व्रत रजत वृत्त रजत वृत्त फलित एते शब्दाः अत्र पठिताः वर्तन्ते। एतेषाम् इतरेतरयोगद्वन्द्वः भवति। सुदीर्घं सूत्रं भवति। अत्र शब्दाः ये वर्तन्ते तेषां प्रकृतिप्रत्ययविभागपूर्वकं परिचयः अग्रिमे पाठे एव करिष्यते। एतं सूत्रम् अग्रिमे पाठे एव पठिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् एवञ्च लिङ्गानुशासनम् इत्याख्यस्य प्रकरणस्य अस्माकं क्रमे नवम एष पाठः सम्पन्नताङ्गतः। तत्रापि नपुंसकलिङ्गाधिकारः इति अवान्तरप्रकरणस्य तृतीय च एष पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे तदेव नवनीतादिसूत्रमादाय पुनः उपस्थितः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।